सरस्वतीमपि यन्ति सस्रोतसः सरस्वती तु पञ्चदासो देशे भवत्सरितः पञ्चामृतं मया नीतं पयोदधिकृतं मधु शर्करा च समायुक्तं स्नानार्थं प्रतिगृह्यतां श्रीभगवते साम्ब सदाशिवाय नमः। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते शुद्धोदकस्नानान्ते गन्धोदकस्नानं चन्द्रोदकस्नानं ओम मा त्वां गंधर्वाः कनस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजा विद्वानिच्छमादमुच्यत। श्री भगवते साम्ब सदाशिवाय नमः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते विजयस्नानम्। ओम मा विजयं धनुः कपर्दिनो विशल्यो बाणवाम् उत अने सन्न्यस्य इक्वा आभूरस्यानि गङ्गदेः। श्री भगवते साम्ब सदाशिवाय नमः। विजयस्नानं समर्पयामि। विजयस्नानान्त शुद्धोदकस्नानम्। ओम मा शुद्धबालः सर्वशुद्धबालो मणिबालस्तया स्विनः शेतः शेताक्षो रूढस्ते रुद्राय पशुपतये कर्णाजामावलिप्ता रौद्रा नमो रूपाः पार्जन्यः शुद्धोदकस्नानं समर्पयामि।